श्री गुरुभ्यो नमः। हरिः ओम्। प्राकृताच्छः उगवादिभ्यो यत कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यान्त्यन आत्मन्विश्वजनभोगोत्तरपदात्खः सर्वपुरुषाभ्याण्णढयौ माणवचरकाभ्याङ्खय तदर्थं विकृतेः प्रकृतौ छदिरुपधिवलेर्ढय वृषभोपानहोर्यः चर्मणोय तदस्य तदस्मिन् स्यादिति परीखायाढय प्राग्वतेष्ठय आरहादगोपुच्छसङ्ख्यापरिमाणाट्ठक असमासे निष्कादिभ्यः शताच्चठन्यता वशते संख्याया अतिशदन्तायाः कन वतो ऋड्वा विंशतित्रिंशद्भ्याण्डवुन्नसंज्ञायां कंसाट्टिठन शूर्पादयन्यतरस्यां शतमानविंशतिकसहस्रवसनादण अध्यर्धपूर्वद्विगोर्लुगसंज्ञायां विभाषाकार्षापणसहस्राभ्यां द्वित्रिपूर्वान्निष्कात विस्ताच्च विंशतिकात्खः खार्या ईकन पणपादमाशशताद्यत शाणाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्यापरिमाणाश्वादेर्यत पुत्राच्छ च सर्वभूमिपृथिवीभ्यामणयौ तस्येश्वरः तत्र विदित इति च लोकसर्वलोकाट्ठय तस्य वापः पात्राष्ठन तदस्मिन् वृद्ध्याय लाभशुल्कोपधादीयते पूरणार्धाट्ठन भागाद्यच्च तद्धरति वहत्या वहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्याण्ठन्कनौ सम्भवत्यवहरति पचति आढकाचितपात्रात्खोऽन्यतरस्यां द्विगोष्ठंश्च कुलिजाल्लुक्खौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्याया संज्ञासङ्घसूत्राध्ययनेषु पङ्क्तिविंशतित्रिंशच्चत्वारिंशत्पञ्चाशत्षष्टिसप्तत्यशीतिनवतिशतं पञ्चदशतौ वर्गे वा सप्तनोय छन्दसि त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायाण्डण तदर्हति छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यो यः छन्दसि च पात्राद्धंश्च कडङ्करदक्षिणाच्छ च स्थालीबिलात् यज्ञर्त्विग्भ्याङ्घखयौ पारायणतुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथश्कन्न पन्थोणनित्यम् उत्तरपथेनाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खयौ द्विगोर्यप षण्मासाण्यच्च अवयसिठंश्च समायाः खः द्विगोर्वा रात्र्यःसंवत्सराच्च वर्षाल्लुक्च चित्तवति नित्यम् षष्टिकाश्षष्टिरात्रेण पच्यन्ते वत्सरान्ताच्च छन्दसि सम्परिपूर्वात्ख च तेन परिचय्यलभ्यकार्यसुकरम् तदस्य ब्रह्मचर्यं तस्य च दक्षिणायज्ञाख्येभ्यः तत्र च दीयते कार्यं भववत व्युष्टादिभ्योण तेन यथा कथा च हस्ताभ्याण्णयतौ सम्पादिनि कर्मवेषाद्यत तस्मै प्रभवति सन्तापादिभ्यः
योगाद्यच्च कर्मण उकय समयस्तदस्य प्राप्तं ऋतोरण छंदसिघय कालाद्यत प्रकृष्टेठय प्रयोजनं विशाखाषाढ़ादण्मंथदण्डयोः अनुप्रवचनादिभ्यश्चः समापनात् सपूर्वपदात् ऐकागारिकक्षौरे आकालिकडाद्यन्तवचने तेन तुल्यं क्रिया चेद्वतिः तत्र तस्येव तदर्हम् उपसर्गाच्छन्दसि धात्वर्थे तस्य भावस्त्वतलौ आचत्वात् ननय पूर्वात् तत्पुरुषादचतुरसङ्गतलवणवटबुधकतरसलसेभ्यः पृथुवादिभ्य इमनिज्वा वर्णदृढादिभ्यश्यै च गुणवचनब्राह्मणादिभ्यः कर्मणि च स्तेनाद्यन्नलोपश्च सख्युर्यः कपिज्ञात्योर्ढक पत्यन्तपुरोहितादिभ्यो यक प्राणभृज्जातिवयोवचनोद्गात्रादिभ्यो य हायनान्तयुवादिभ्योण इगन्ताच्च लघुपूर्वात् योपधाद्गुरूपोत्तमाद्भूय द्वन्द्वमनोज्ञादिभ्यश्च गोत्रचरणाच्छ्लाघात्याकारतदवेतेषु होत्राभ्यश्छः ब्रह्मणस्त्वः प्राक्रीताच्छताच्च सर्वभूमिसप्तनोयमासात् तस्मै प्रभवति ननय पूर्वाच्छोडश इति पञ्चमाध्याये प्रथमः पादः धान्यानां भवने क्षेत्रे खय व्रीहिशाल्योर्ढक यवयवकषष्टिकाद्यत विभाषातिलमाशो मा भङ्गाणुभ्यः सर्वचर्मणः कृतः खखयौ यथा मुखसम्मुखस्य दर्शनः खः तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति आप्रपदं प्राप्नोति अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु परोवरपरम्परपुत्रपौत्रमनुभवति अवारपारात्यन्तानुकामङ्गामी समां समां विजायते अध्यश्वीनावष्टब्धे आगवीनः अनुग्बलङ्गामी अध्वनो यत्खौ अभ्यमित्राच्छ च गोष्ठात्खय भूतपूर्वे अश्वस्यैकाहगमः शालीनकौपीने अधृष्टा कार्ययोः व्रातेन जीवति साप्तपदीनं सख्यं हय्यङ्गवीनं संज्ञायां तस्य पाकमूले पील्वादिकर्णादिभ्यः गुणब्जाः च पक्षात्तिः तेन वित्तश्चुञ्चुप्चणपौ विनयभ्यान्नानायौ न सह वेश्चालच्छङ्कटचौ सम्प्रोद्धश्चकटच अवात्कुटारच्च न तेनासिकाया संज्ञायाण्टीटैनाटज् भ्रटचः नेर्बिडज्बिरीसचौ इनच्पिटच्चिकचि च उपाधिभ्यान्त्यकन्नासन्नारूढयोः कर्मणि घटोठ च तदस्य सञ्जातन्तारकादिभ्य इत च प्रमाणे द्वयसच्दघ्नैमात्रचः पुरुषहस्तेभ्यामञ्च यत्तदेतेभ्यः परिमाणे वतुप किमिदं भ्यां वोघः किमस्सङ्ख्या परिमाणेडति च सङ्ख्याया अवयवे तयप द्वित्रिभ्यान्तयस्या यज्वा उभादुदात्तो नित्यं तदस्मिन्नधिकमिति दशान्ताड्डः षदन्तविंशतेश्च सङ्ख्याया गुणस्य निमाने मयट तस्य पूरणे डट नान्तादसङ्ख्यादेर्मट थट्चच्छन्दसि षट्कतिकतिपयचतुरान्थुक बहुपूगगणसङ्घस्य तिथुक वतोरिथुक द्वेस्तीयः त्रेः सम्प्रसारणञ्च
विंशत्यादिभ्यस्तमडन्यतरस्याम् नित्यं शतादिमासार्धमाससंवत्सराच्च षष्ट्यादेश्च संख्यादेः मतौ छस्सूक्तसाम्नोः अध्यायानुवाकयोर्लुक विमुक्तादिभ्योण गोषदादिभ्यो पुन तत्र कुशलः पथः आकर्षादिभ्यः कन धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने सस्येन परिजातः अंशंहारी तन्त्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्याङ्कारिणि अधिकम् अनुकाभिकाभिकः कमिता पार्श्वेनान्विच्छति अयशूलदण्डाजिनाभ्यां ठक्ठयौ तावतिथं ग्रहणमिति लुग्वा स एषां ग्रामणीः शृङ्खलमस्य बन्धनं गर्भे उत्क उन्मनाः कालप्रयोजनाद्रोगे तदस्मिन्नन्नं प्राये संज्ञायां कुल्माशादय श्रोत्रियांश्छन्दोधीते श्राद्धमनेन भुक्तमिनिठनौ पूर्वादिनिः सपूर्वाच्च इष्टादिभ्यश्च छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि अनुपद्यन्वेष्टा साक्षाद्द्रष्टरि संज्ञायां क्षेत्रियच्परक्षेत्रे चिकित्स्यः इन्द्रियमिन्द्रलिङ्गमिन्द्रदृष्टमिन्द्रसृष्टमिन्द्रजुष्टमिन्द्रदत्तमिति वा तदस्यास्त्यस्मिन्निति मतुप रसादिभ्यश्च प्राणिस्थादातोलजन्यतरस्यां सिध्मादिभ्यश्च वत्सांसाभ्यां कामबले फेनादिलच्च लोमादिपामादिपिच्छादिभ्यश्च नेलचः प्रज्ञाश्रद्धार्चाभ्योणः तपःसहस्राभ्यां विनीनी अञ्च सिकताशर्कराभ्याञ्च देशे लुबिलचौ च दन्त उन्नत उरच ऊषशुषिमुष्कमधोरः द्युद्रुभ्यां मह केशाद्वोऽन्यतरस्यां गाण्ड्यजगात्संज्ञायां काण्डाण्डादीरन्नीरचौ रजः कृष्यासुति परिषदो बलच दन्तशिखात्संज्ञायां ज्योत्स्नातमिश्राशृङ्गिणोर्जस्विन्नोर्जस्वल गोमिन्मलिनमलीमसाः अत इनिठनौ व्रीह्यादिभ्यश्च तुन्दादिभ्य इलच्च एकगोपूर्वाठ्य नित्यं शतसहस्रान्ताच्च निष्कात रूपादाहत प्रशंसयोर्यप अस्मायामेधास्रजो विनिः बहुलं छन्दसि ऊर्णायायुस वाचोऽग्मिनिः आलजाटचौ बहुभाषिणि स्वामिन्नैश्वर्ये अर्ष आदिभ्यो च द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः वातातीसाराभ्याङ्कुक्च वयसि पूरणात् सुखादिभ्यश्च धर्मशीलवर्णान्ताच्च हस्ताज्जातौ वर्णाद्ब्रह्मचारिणि पुष्करादिभ्यो देशे बलादिभ्यो मतुबन्यतरस्यां संज्ञायां मन्माभ्यां कंशंभ्यां बभयुस्तितुतयसः तुन्दिबलिवटेर्भः अहं शुभमोर्युस धान्यानां व्रातेन किमो विमुक्तादिभ्यः कालप्रयोजनात् प्रज्ञा श्रद्धा स्मायामेधा विंशतिः इति पञ्चमाध्याये द्वितीयः पादः प्राग्दिशो विभक्तिः किं सर्वनाम बहुभ्यो द्व्यादिभ्यः इदम इष एतेतौ रथोः एतदो न सर्वस्य सोऽन्यतरस्यान्दिक् पञ्चम्यास्तसिल तसेश्च
पर्यभिभ्याञ्च सप्तम्यास्त्रल इदमोहः किमोत वाह च छन्दसि इतराभ्योऽपि दृश्यन्ते सर्वैकान्यकी यत्तदः कालेदा इदमोर्हिल अधुना दानीं च तदोदा च तयोर्दार्हिलौ च छन्दसि अनद्यतनेर्हिलन्यतरस्यां सद्यः परुत्परार्यैषमः परेद्यव्यद्यपूर्वेद्युरन्येद्युरन्यतरेद्युरितरेद्युरपरेद्युरधरेद्युरुभयेद्युरुत्तरेद्युः प्रकारवचनेथाल इदमस्थमुः किमश्च था हेतौ च छन्दसि दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः दक्षिणोत्तराभ्यामतसु च विभाषापरावराभ्याम् अञ्चेर्लुक उपर्युपरिष्टात् पश्चात् पश्चपश्चाच्छन्दसि उत्तराधरदक्षिणादातिः येन वन्यतरस्यामदूरे पञ्चम्याः दक्षिणादा च आहि च दूरे उत्तराच्च पूर्वाधरावराणामसि पुरधवश्चैषाम् अस्ताति च विभाषावरस्य सङ्ख्याया विधार्थेधा अधिकरणविचाले च एकाद्धोऽध्यमुयन्यतरस्यां द्वित्रियोश्च धमुय एधाच्च याप्येपाशप पूरणाद्भागेति ह्यादन प्रागेकादशभ्योच्छन्दसि षष्ठाष्टमाभ्याञ्च मानपश्वङ्गयोः कन्दुकौ च एकादाकिनिच्चा सहाये भूतपूर्वे चरट षष्ठ्यारूप्य च अतिशायने तमभिष्ठनौ तिङश्च द्विवचनविभज्योपपदे तरबीयसुनौ अजादिगुणवचनादेव तुच्छन्दसि प्रशस्यस्यश्रः ज्यच वृद्धस्य च अन्तिकबाढयोर्नेदसाधौ युवाल्पयोः कनन्यतरस्यां विन्मतोर्लुक प्रशंसायां रूपप ईषदसमाप्तौ कल्पब्देश्यदेशीयरः विभाषासुपो बहुष्पुरस्तात्तु प्रकारवचने जातीयर प्रागिवात्कः अव्ययसर्वनां नाम कच् प्राक्तेः कस्यचदः अज्ञाते कुत्सिते संज्ञायाङ्कन अनुकम्पायां नीतौ च तद्युक्तात् बह्वचो मनुष्यनां नष्ठजवा घनिलचौ च प्राचामुपादेरडज्वुचौ च जातिनां नःकन अजिनान्तस्योत्तरपदलोपश्च थाजादावूर्ध्वन्वितीयादशः शेवलसुपरिविशालवरुणार्यमादीनां तृतीयात् अल्पे ह्रस्वे संज्ञायाङ्कन कुटीशमीशुण्डाभ्योरः कुत्वाडुप च कासूगोणीभ्यांष्ठर च वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे कियत्तदोर्निर्धारणे द्वयोरेकस्य ढतर च वा बहूनां जातिपरिप्रश्नेडतम च एकाच्च प्राचाम् अवक्षेपणेकन इवे प्रतिकृतौ संज्ञायाञ्च लुम्मनुष्ये जीविकार्थे चापण्ये देवपथादिभ्यश्च वस्तेर्ढय शिलायाढः शाखादिभ्यो यः द्रव्यञ्च भव्ये कुशाग्राच्छः समासाच्च तद्विषयात् शर्करादिभ्योण अङ्गुल्यादिभ्यष्ठक एकशालायाष्ठजन्यतरस्यां कर्कलोहितादीकक प्रत्नपूर्वविश्वे मात्थाल्छन्दसि पूगाञ्यो ग्रामणी पूर्वात् व्रातश्वयोरस्त्रियाम् आयुधजीविसङ्घाञ्यड्वाहिकेष्वब्राह्मणराजन्यात्
वृकाट्टेण्यण दामन्यादित्रिगर्तषष्ठाच्छः परश्वादियौ धेयादिभ्योणयौ अभिजिद्विदभृच्छालावच्छिखा वच्छमीवदूर्णा वच्छ्रुमदणो यय यादयस्तद्राजाः प्राग्दिशो नद्यतनेर्विभाषाज्य च जातिनां नो वस्तेरेको न विंशतिः इति पञ्चमाध्याये तृतीयः पादः पादशतस्य संख्यादेर्वीप्सायां वुन्लोपश्च दण्डव्यवसर्गयोश्च स्थूलादिभ्यः प्रकारवचनेकन अनत्यन्तगतौक्तात् नसामि वचने बृहत्या आच्छादने अषडक्षाशितं वलंकरमालं पुरुषाध्युत्तरपदात्खः विभाषांशेरधिक्स्त्रियां जात्यन्ताच्छ बन्धुनि स्थानान्ताद्विभाषासस्थानेनेति चेत् किमेत्तिङौ व्ययघादां वद्रव्यप्रकर्षे अमुचच्छन्दसि अनुगादिनष्ठक णच स्त्रियामय अणिनुणः विसारिणो मत्स्ये संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसु च द्वित्रिचतुर्भ्यः सु च एकस्य सकृच्च विभाषा बहोर्धा विप्रकृष्टकाले तत्प्रकृतवचने मयट समूहवच्च बहुषु अनन्तावसथेति हभेशजाह्यः देवतान्तात्तादर्थ्येयत पादार्घाभ्याञ्च अतिथेर्यः देवात्तल अवेः कः यावादिभ्यः कन लोहितान्मणौ वर्णे च नित्ये रक्ते कालाच्च विनयादिभ्यष्ठक वाचोऽव्याहृतार्थायाम् तद्युक्तात्कर्मणोण ओषधेरजातौ प्रज्ञादिभ्यश्च मृदस्तिकन सस्नौ प्रशंसायां वृगज्येष्ठाभ्यान्तिल्तातिलौ च छन्दसि बह्वल्पार्थाच्छस्कारकादन्यतरस्यां सङ्ख्यैकवचनाच्च वीप्सायां प्रतियोगे पञ्चम्यास्तसि हि अपादाने चाहीयरुहोः अतिग्रहाव्यथनक्षेपेष्वकर्तरितृतीयायाः हीयमानपापयोगाच्च षष्ठ्याव्याश्रये रोगाच्चापनयने अभूततद्भावे कृभ्वस्तियोगे सम्प्रद्यकर्तरिच्छ्विः अरुर्मनश्चक्षुश्चेतोरहो रजसां लोपश्च विभाषा सातिकार्त्स्न्ये अभिविधौ सम्पदा च तदधीनवचने देयेत्रा च देवमनुष्यपुरुषपुरुमर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम् अव्यक्तानुकरणाद्दिव्यजवरार्धादनितौडा च कृयो द्वितीयतृतीयशम्भबीजात्कृशौ संख्यायाश्च गुणान्तायाः समयाच्छयापनायां सपत्रनिष्पत्रादतिव्यथने निष्कुलान्निष्कोषणे सुखप्रियादानुलोम्ये दुःखात्प्रातिलोम्ये शूलात्पाके सत्यादशपथे मद्रात्परिवापणे समासान्ताः न पूचनात् किमहाक्षेपे नयस्तत्पुरुषात् पथो विभाषा बहुव्रीहौ संख्येयेडच बहुगणात् ऋक्पूरब्धूः पथामानक्षे अश्प्रत्यन्वपूर्वात्सामलोम्नः अक्ष्णो दर्शनात् अचतुरविचतुरसुचतुरस्त्रीपुंसधेन्वनडुहर्क्सामवाङ्मनसाक्षिभ्रुव दारगवोर्वष्ठीवपदष्ठीवनक्तन्दिवरात्रिन्दिवाहरदि वसरजसनिश्रेयस पुरुषायुषद्व्यायुषत्रियायुषर्ग्यजुषजातोक्षमहोक्षवृद्धोक्षोपशुनगोष्ठश्वाः
ब्रह्महस्तिभ्यां वरचसः अवसमन्धेभ्यस्तमसः श्वसो वसीयश्रेयसः अन्ववतप्ताद्रहसः प्रतेरुरसः सप्तमी स्थात अनुगवमाया मे द्विस्तावात्रिस्तावावेदिः उपसर्गादध्वनः तत्पुरुषस्याङ्गुले सङ्ख्याव्ययादेः अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः अह्नोन्न एतेभ्यः न सङ्ख्यादेः समाहारे उत्तमैकाभ्याञ्च राजाः सखिभ्यश्च च घोरतद्धितलुकि अग्राख्यायामुरसः अनोष्मायः सरसाञ्चातिसंज्ञयोः ग्रामकौटाभ्याञ्च तक्ष्णः अतेष्णः उपमानादप्रहणिषु उत्तरमृगपूर्वाच्च सक्ष्णः नावोद्विगोः अर्धाच्च खार्याः प्राचां द्वित्रिभ्यामञ्जलेः अनसन्तानपुंसकाच्छन्दसि ब्रह्मणो जानपदाख्यायां कुमहद्भ्यामन्यतरस्यां द्वन्द्वाच्युदशहान्तात्समाहारे अव्ययीभावे शरत्प्रभृतिभ्यः अनश्च नपुंसकादन्यतरस्यां नदीपौर्णमास्याग्रहायणीभ्यः छयः गिरेश्च सेनकस्य बहुव्रीहौ सख्यक्ष्णो स्वाङ्गाच्छ च अङ्गुलेर्दारुणिः द्वित्रिभ्यां शमूर्ध्नः अपूरणी प्रमाण्योः अन्तर्बहिर्भ्याञ्चलोम्नः अयनासिकाया संज्ञायान्न सञ्चास्थूलात् उपसर्गाच्च सुप्रातसुष्वसुदिवशारिकुक्षचतुरश्रेणीपदाजपदप्रोष्ठपदाः नैदुःसुभ्यो हलिसख्योरन्यतरस्यां नित्यमसिच् प्रजा मेधयोः बहुप्रजाश्छन्दसि धर्मादनिच् केवलात् जम्भासु हरिततृणसोमेभ्यः दक्षिणेर्मालुब्धयोगे इच्कर्मव्यतिहारे द्विदण्ड्यादिभ्यश्च प्रसंभ्याञ्चानुनोर्ध्न्युः ऊर्ध्वाद्विभाषा ऊधसोनग धनुषश्च वा संज्ञायां जायायानिग गन्धस्येदुत्पूतिसुसुरभिभ्यः अल्पाख्यायाम् उपमानाच्च पादस्य लोपो हस्त्यादिभ्यः कुम्भपदीषु च सङ्ख्यासु पूर्वस्य वयसिदन्तस्य दतृ छन्दसि स्त्रियां संज्ञायां विभाषाश्यावारोकाभ्याम् अग्रान्तशुद्धशुभ्रवृषवराहेभ्यश्च ककुदस्यावस्थायां लोपः त्रिककुत्पर्वते उद्विभ्यां काकुदस्य पूर्णाद्विभाषा सुहृद्दुर्हृदौ मित्रामित्रयोः पुरः प्रभृतिभ्यः कप इन स्त्रियां नाद्रियुतश्च शेषाद्विभाषा न संज्ञायाम् ईयसश्च वन्दिते भ्रातुः हृतश्छन्दसि नाडीतन्त्रियोस्वाङ्गे निष्प्रवाणिश्च पादशतस्य तत्प्रकृतवृकज्येष्ठाभ्यां सपत्रान्ववतप्तात् खार्याने दुःसुभ्यो वयसि विंशतिः इति पञ्चमाध्याये चतुर्थः पादः इति पञ्चमोऽध्यायः हरिः ॐ।